श्रीकृष्णाय परब्रह्मणे नमः। पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसस्सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः शिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमिदं समागतो भवो भवत्सेवकदर्शनादृतः प्रकाशमासाध्य पुरप्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममीजलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीश्वियान् बभूवकालो ध्रुववन्न शीघ्रता तपोभिरेषामति मातृवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयात नारदप्रदर्शितात्मा भवदात्मतां ययौ कृपाबलेनैव पुरप्रचेतसां प्रकाशमागापतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसां तावदयाचतामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौरुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तयारमध्वं दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति ज्ञगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथा विधः त्वमीशवातालयनाथ पाहि मां श्रीकृष्णाय परब्रह्मणे नमः।